श्रीमात्रे नमः भगवद्गीता भगवद्गीतातिथवद्यायं कर्मसंन्यासयोगम् ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ पञ्चमोऽध्यायः अर्जुन उवाच संन्यासं कर्मणा कृष्ण पुनर्योगं च शंससि यच्छ्रेयये तयोरे तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसंन्यासी यो न त्वेष्टिनकाङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं वन्दात् प्रमुच्यते साङ्ख्ययोगौ पृथक्पालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यग् उभयोर्विन्दते फलं साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगै च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशैन् जिघ्रन् नष्टङ्गच्छन् स्वपैश्वसन् प्रलपन् विसृजन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधायकर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकी अयुक्तः कामकारेण फले शक्तो निबध्यते सर्वकर्माणि मनसा संज्ञस्यास्ते सुखं वशी न पुरे देहि नैव कुर्वन्न कारयन्न कर्तृन्त्वन्न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते पापन्न चैव सुकृतं विभुः अज्ञानेनावृतै मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानै येषां नाशितमात्मनः प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानस्तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्ते ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे कविहस्तिनि शुनिचैवश्वपाके च च समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म ब्रह्मणि ते स्थिता न प्रियं प्राप्य नोद्धिजेत् प्राप्य च प्रियं स्थिरबुद्धिर सम्मोढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्य स्पर्शे आत्मा विन्दत्यात्मनि यत्सुखं सब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते हि संस्पर्शजाभोगा दुःखयोनय एव ते आद्यन्तमन्तः कौन्तेय न तेषु रमते बुधः शक्नोतीहैव यः सोढुं क्राम क्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामस्तथान्तर्ज्योति रेवयः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानस् काम क्रोधवियुक्तानाय यतीनायत चेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां परिषान् कृत्वा चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धिमुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधो यः सदा मुक्त एव सह भोक्तारच्च तपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूताना ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसंन्यासयोगो नाम पञ्चमोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु हरे कृष्ण